श्रीकुलदेवी कुलपितृदोषशान्ति स्तोत्रम्। कुलदेवीं शरणं वन्दे कुलसंरक्षणे रतां, पितृदेवता संयोक्तां दोषनाशकरीं सदा। कुलस्य मूलं देवी त्वं, पितरः पालनं सदा। तयोः कृपा प्रसादेन शान्तिर्भवतु मे गृहे। अज्ञातकृतदोषांश्च ज्ञाताश्चापि मया कृतान्, कुलपितृकृपादृष्ट्या शमय त्वं नमोऽस्तु ते। पितृऋणप्रभवाः क्लेशाः कुलदोषसमुद्भवाः, तव स्मरणमात्रेण नश्यन्तु देवि सर्वदा। यत्र यत्र कुलोत्पत्तिर्वर्तते मम सर्वदा, तत्र तत्र सुखं शान्तिं स्थापय त्वं जगन्मयी। अपुत्रता दरिद्रत्वं रोगशोकभयाकुलं, कुलपितृप्रसादेन विनश्यतु नमोऽस्तु ते। निवर्तय गृहकलहं बाधां च विविधां शुभे। कुलदेवी नमस्तुभ्यं पितृशान्तिप्रदायिनी। गूढदोषाः समुत्पन्नाः पूर्वजैः सञ्चिताः किल, तव पूजा प्रभावेण शान्तिं यान्तु न संशयः। कुलदेवी पितृसहिता रक्ष मां शरणागतं, वंशवृद्धिं यशः शान्तिं देहि मे वरदायिनी। कुलदेवीं शरणं वन्दे कुलसंरक्षणे रतां, पितृदेवता संयोक्तां दोषनाशकरीं सदा। कुलस्य मूलं देवी त्वं, पितरः पालनं सदा। तयोः कृपा प्रसादेन शान्तिर्भवतु मे गृहे। अज्ञातकृतदोषांश्च ज्ञाताश्चापि मया कृतान्, कुलपितृकृपादृष्ट्या शमय त्वं नमोऽस्तु ते। पितृऋणप्रभवाः क्लेशाः कुलदोषसमुद्भवाः, तव स्मरणमात्रेण नश्यन्तु देवि सर्वदा। यत्र यत्र कुलोत्पत्तिर्वर्तते मम सर्वदा, तत्र तत्र सुखं शान्तिं स्थापय त्वं जगन्मयी। अपुत्रता दरिद्रत्वं रोगशोकभयाकुलं, कुलपितृप्रसादेन विनश्यतु नमोऽस्तु ते। निवर्तय गृहकलहं बाधां च विविधां शुभे। कुलदेवी नमस्तुभ्यं पितृशान्तिप्रदायिनी। गूढदोषाः समुत्पन्नाः पूर्वजैः सञ्चिताः किल, तव पूजा प्रभावेण शान्तिं यान्तु न संशयः। कुलदेवी पितृसहिता रक्ष मां शरणागतं, वंशवृद्धिं यशः शान्तिं देहि मे वरदायिनी। कुलदेवीं शरणं वन्दे कुलसंरक्षणे रतां, पितृदेवता संयोक्तां दोषनाशकरीं सदा। कुलस्य मूलं देवी त्वं, पितरः पालनं सदा। तयोः कृपा प्रसादेन शान्तिर्भवतु मे गृहे। अज्ञातकृतदोषांश्च ज्ञाताश्चापि मया कृतान्, कुलपितृकृपादृष्ट्या शमय त्वं नमोऽस्तु ते। पितृऋणप्रभवाः क्लेशाः कुलदोषसमुद्भवाः, तव स्मरणमात्रेण नश्यन्तु देवि सर्वदा।
यत्र यत्र कुलोत्पत्तिर्वर्तते मम सर्वदा तत्र तत्र सुखं शान्तिं स्थापय त्वं जगन्मयी अपुत्रता दरिद्रत्वं रोगशोकभयाकुलं कुलपितृप्रसादेन विनश्यतु नमोऽस्तु ते निवर्तय गृहकलहं बाधां च विविधां शुभे कुलदेवी नमस्तुभ्यं पितृशान्तिप्रदायिनी गूढदोषाः समुत्पन्नाः पूर्वजैः सञ्चिताः किल तव पूजा प्रभावेण शान्तिं यान्तु न संशयः कुलदेवी पितृसहिता रक्ष मां शरणागतं वंशवृद्धिं यशः शान्तिं देहि मे वरदायिनी कुलदेवीं शरणं वन्दे कुलसंरक्षणे रतां पितृदेवता संयुक्तां दोषनाशकरीं सदा कुलस्य मूलं देवी त्वं पितरः पालनं सदा तयोः कृपाप्रसादेन शान्तिर्भवतु मे गृहे अज्ञातकृतदोषांश्च ज्ञाताश्चापि मया कृतान् कुलपितृकृपादृष्ट्या शमय त्वं नमोऽस्तु ते पितृऋणप्रभवाः क्लेशाः कुलदोषसमुद्भवाः तव स्मरणमात्रेण नश्यन्तु देवि सर्वदा यत्र यत्र कुलोत्पत्तिर्वर्तते मम सर्वदा तत्र तत्र सुखं शान्तिं स्थापय त्वं जगन्मयी अपुत्रता दरिद्रत्वं रोगशोकभयाकुलं कुलपितृप्रसादेन विनश्यतु नमोऽस्तु ते निवर्तय गृहकलहं बाधां च विविधां शुभे कुलदेवी नमस्तुभ्यं पितृशान्तिप्रदायिनी गूढदोषाः समुत्पन्नाः पूर्वजैः सञ्चिताः किल तव पूजा प्रभावेण शान्तिं यान्तु न संशयः कुलदेवी पितृसहिता रक्ष मां शरणागतं वंशवृद्धिं यशः शान्तिं देहि मे वरदायिनी कुलदेवीं शरणं वन्दे कुलसंरक्षणे रतां पितृदेवता संयुक्तां दोषनाशकरीं सदा कुलस्य मूलं देवी त्वं पितरः पालनं सदा तयोः कृपाप्रसादेन शान्तिर्भवतु मे गृहे अज्ञातकृतदोषांश्च ज्ञाताश्चापि मया कृतान् कुलपितृकृपादृष्ट्या शमय त्वं नमोऽस्तु ते पितृऋणप्रभवाः क्लेशाः कुलदोषसमुद्भवाः तव स्मरणमात्रेण नश्यन्तु देवि सर्वदा यत्र यत्र कुलोत्पत्तिर्वर्तते मम सर्वदा तत्र तत्र सुखं शान्तिं स्थापय त्वं जगन्मयी अपुत्रता दरिद्रत्वं रोगशोकभयाकुलं कुलपितृप्रसादेन विनश्यतु नमोऽस्तु ते निवर्तय गृहकलहं बाधां च विविधां शुभे कुलदेवी नमस्तुभ्यं पितृशान्तिप्रदायिनी गूढदोषाः समुत्पन्नाः पूर्वजैः सञ्चिताः किल तव पूजा प्रभावेण शान्तिं यान्तु न संशयः कुलदेवी पितृसहिता रक्ष मां शरणागतं
वंशवृद्धिं यशः शान्तिं देहि मे वरदायिनी कुलदेवीं शरणं वन्दे कुलसंरक्षणे रतां पितृदेवता संयुक्तां दोषनाशकरीं सदा कुलस्य मूलं देवी त्वं पितरः पालनं सदा तयोः कृपाप्रसादेन शान्तिर्भवतु मे गृहे अज्ञातकृतदोषांश्च ज्ञाताश्चापि मया कृतान् कुलपितृकृपादृष्ट्या शमय त्वं नमोऽस्तु ते पितृऋणप्रभवाः क्लेशाः कुलदोषसमुद्भवाः तव स्मरणमात्रेण नश्यन्तु देवि सर्वदा यत्र यत्र कुलोत्पत्तिर्वर्तते मम सर्वदा तत्र तत्र सुखं शान्तिं स्थापय त्वं जगन्मयी अपुत्रता दरिद्रत्वं रोगशोकभयाकुलं कुलपितृप्रसादेन विनश्यतु नमोऽस्तु ते निवर्तय गृहकलहं बाधां च विविधां शुभे कुलदेवी नमस्तुभ्यं पितृशान्तिप्रदायिनी गूढदोषाः समुत्पन्नाः पूर्वजैः सञ्चिताः किल तव पूजा प्रभावेण शान्तिं यान्तु न संशयः कुलदेवी पितृसहिता रक्ष मां शरणागतं वंशवृद्धिं यशः शान्तिं देहि मे वरदायिनी कुलदेवीं शरणं वन्दे कुलसंरक्षणे रतां पितृदेवता संयुक्तां दोषनाशकरीं सदा कुलस्य मूलं देवी त्वं पितरः पालनं सदा तयोः कृपाप्रसादेन शान्तिर्भवतु मे गृहे अज्ञातकृतदोषांश्च ज्ञाताश्चापि मया कृतान् कुलपितृकृपादृष्ट्या शमय त्वं नमोऽस्तु ते पितृऋणप्रभवाः क्लेशाः कुलदोषसमुद्भवाः तव स्मरणमात्रेण नश्यन्तु देवि सर्वदा यत्र यत्र कुलोत्पत्तिर्वर्तते मम सर्वदा तत्र तत्र सुखं शान्तिं स्थापय त्वं जगन्मयी अपुत्रता दरिद्रत्वं रोगशोकभयाकुलं कुलपितृप्रसादेन विनश्यतु नमोऽस्तु ते निवर्तय गृहकलहं बाधां च विविधां शुभे कुलदेवी नमस्तुभ्यं पितृशान्तिप्रदायिनी गूढदोषाः समुत्पन्नाः पूर्वजैः सञ्चिताः किल तव पूजा प्रभावेण शान्तिं यान्तु न संशयः कुलदेवी पितृसहिता रक्ष मां शरणागतं वंशवृद्धिं यशः शान्तिं देहि मे वरदायिनी कुलदेवीं शरणं वन्दे कुलसंरक्षणे रतां पितृदेवता संयुक्तां दोषनाशकरीं सदा कुलस्य मूलं देवी त्वं पितरः पालनं सदा तयोः कृपाप्रसादेन शान्तिर्भवतु मे गृहे अज्ञातकृतदोषांश्च ज्ञाताश्चापि मया कृतान् कुलपितृकृपादृष्ट्या शमय त्वं नमोऽस्तु ते पितृऋणप्रभवाः क्लेशाः कुलदोषसमुद्भवाः तव स्मरणमात्रेण नश्यन्तु देवि सर्वदा
यत्र यत्र कुलोत्पत्तिर्वर्तते मम सर्वदा तत्र तत्र सुखं शान्तिं स्थापय त्वं जगन्मयी अपुत्रता दरिद्रत्वं रोगशोकभयाकुलं कुलपितृप्रसादेन विनश्यतु नमोऽस्तु ते निवर्तय गृहकलहं बाधां च विविधां शुभे कुलदेवी नमस्तुभ्यं पितृशान्तिप्रदायिनी गूढदोषाः समुत्पन्नाः पूर्वजैः सञ्चिताः किल तव पूजा प्रभावेण शान्तिं यान्तु न संशयः कुलदेवी पितृसहिता रक्ष मां शरणागतं वंशवृद्धिं यशः शान्तिं देहि मे वरदायिनी कुलदेवीं शरणं वन्दे कुलसंरक्षणे रतां पितृदेवता संयुक्तां दोषनाशकरीं सदा कुलस्य मूलं देवी त्वं पितरः पालनं सदा तयोः कृपाप्रसादेन शान्तिर्भवतु मे गृहे अज्ञातकृतदोषाश्च ज्ञाताश्चापि मया कृतान् कुलपितृकृपादृष्ट्या शमय त्वं नमोऽस्तु ते पितृऋणप्रभवाः क्लेशाः कुलदोषसमुद्भवाः तव स्मरणमात्रेण नश्यन्तु देवि सर्वदा यत्र यत्र कुलोत्पत्तिर्वर्तते मम सर्वदा तत्र तत्र सुखं शान्तिं स्थापय त्वं जगन्मयी अपुत्रता दरिद्रत्वं रोगशोकभयाकुलं कुलपितृप्रसादेन विनश्यतु नमोऽस्तु ते निवर्तय गृहकलहं बाधां च विविधां शुभे कुलदेवी नमस्तुभ्यं पितृशान्तिप्रदायिनी गूढदोषाः समुत्पन्नाः पूर्वजैः सञ्चिताः किल तव पूजा प्रभावेण शान्तिं यान्तु न संशयः कुलदेवी पितृसहिता रक्ष मां शरणागतं वंशवृद्धिं यशः शान्तिं देहि मे वरदायिनी कुलदेवीं शरणं वन्दे कुलसंरक्षणे रतां पितृदेवता संयुक्तां दोषनाशकरीं सदा कुलस्य मूलं देवी त्वं पितरः पालनं सदा तयोः कृपाप्रसादेन शान्तिर्भवतु मे गृहे अज्ञातकृतदोषाश्च ज्ञाताश्चापि मया कृतान् कुलपितृकृपादृष्ट्या शमय त्वं नमोऽस्तु ते पितृऋणप्रभवाः क्लेशाः कुलदोषसमुद्भवाः तव स्मरणमात्रेण नश्यन्तु देवि सर्वदा यत्र यत्र कुलोत्पत्तिर्वर्तते मम सर्वदा तत्र तत्र सुखं शान्तिं स्थापय त्वं जगन्मयी अपुत्रता दरिद्रत्वं रोगशोकभयाकुलं कुलपितृप्रसादेन विनश्यतु नमोऽस्तु ते निवर्तय गृहकलहं बाधां च विविधां शुभे कुलदेवी नमस्तुभ्यं पितृशान्तिप्रदायिनी गूढदोषाः समुत्पन्नाः पूर्वजैः सञ्चिताः किल तव पूजा प्रभावेण शान्तिं यान्तु न संशयः कुलदेवी पितृसहिता रक्ष मां शरणागतं
वंशवृद्धिं यशः शान्तिं देहि मे वरदायिनी कुलदेवीं शरणं वन्दे कुलसंरक्षणे रतां पितृदेवता संयुक्तां दोषनाशकरीं सदा कुलस्य मूलं देवी त्वं पितरः पालनं सदा तयोः कृपाप्रसादेन शान्तिर्भवतु मे गृहे अज्ञातकृतदोषांश्च ज्ञाताश्चापि मया कृतान् कुलपितृकृपादृष्ट्या शमयत्वं नमोऽस्तु ते पितृऋणप्रभवाः क्लेशाः कुलदोषसमुद्भवाः तव स्मरणमात्रेण नश्यन्तु देवि सर्वदा यत्र यत्र कुलोत्पत्तिर्वर्तते मम सर्वदा तत्र तत्र सुखं शान्तिं स्थापय त्वं जगन्मयी अपुत्रता दरिद्रत्वं रोगशोकभयाकुलं कुलपितृप्रसादेन विनश्यतु नमोऽस्तु ते निवर्तय गृहकलहं बाधां च विविधां शुभे कुलदेवी नमस्तुभ्यं पितृशान्तिप्रदायिनी गूढदोषाः समुत्पन्नाः पूर्वजैः सञ्चिताः किल तव पूजा प्रभावेण शान्तिं यान्तु न संशयः कुलदेवी पितृसहिता रक्ष मां शरणागतं वंशवृद्धिं यशः शान्तिं देहि मे वरदायिनी कुलदेवीं शरणं वन्दे कुलसंरक्षणे रतां पितृदेवता संयुक्तां दोषनाशकरीं सदा कुलस्य मूलं देवी त्वं पितरः पालनं सदा तयोः कृपाप्रसादेन शान्तिर्भवतु मे गृहे अज्ञातकृतदोषांश्च ज्ञाताश्चापि मया कृतान् कुलपितृकृपादृष्ट्या शमयत्वं नमोऽस्तु ते पितृऋणप्रभवाः क्लेशाः कुलदोषसमुद्भवाः तव स्मरणमात्रेण नश्यन्तु देवि सर्वदा यत्र यत्र कुलोत्पत्तिर्वर्तते मम सर्वदा तत्र तत्र सुखं शान्तिं स्थापय त्वं जगन्मयी अपुत्रता दरिद्रत्वं रोगशोकभयाकुलं कुलपितृप्रसादेन विनश्यतु नमोऽस्तु ते निवर्तय गृहकलहं बाधां च विविधां शुभे कुलदेवी नमस्तुभ्यं पितृशान्तिप्रदायिनी गूढदोषाः समुत्पन्नाः पूर्वजैः सञ्चिताः किल तव पूजा प्रभावेण शान्तिं यान्तु न संशयः कुलदेवी पितृसहिता रक्ष मां शरणागतं वंशवृद्धिं यशः शान्तिं देहि मे वरदायिनी कुलदेवीं शरणं वन्दे कुलसंरक्षणे रतां पितृदेवता संयुक्तां दोषनाशकरीं सदा कुलस्य मूलं देवी त्वं पितरः पालनं सदा तयोः कृपाप्रसादेन शान्तिर्भवतु मे गृहे अज्ञातकृतदोषांश्च ज्ञाताश्चापि मया कृतान् कुलपितृकृपादृष्ट्या शमयत्वं नमोऽस्तु ते पितृऋणप्रभवाः क्लेशाः कुलदोषसमुद्भवाः तव स्मरणमात्रेण नश्यन्तु देवि सर्वदा
यत्र यत्र कुलोत्पत्तिर्वर्तते मम सर्वदा तत्र तत्र सुखं शान्तिं स्थापय त्वं जगन्मयी अपुत्रता दरिद्रत्वं रोगशोकभयाकुलं कुलपितृप्रसादेन विनश्यतु नमोऽस्तु ते निवर्तय गृहकलहं बाधां च विविधां शुभे कुलदेवी नमस्तुभ्यं पितृशान्तिप्रदायिनी गूढदोषाः समुत्पन्नाः पूर्वजैः सञ्चिताः किल तव पूजा प्रभावेण शान्तिं यान्तु न संशयः कुलदेवी पितृसहिता रक्ष मां शरणागतं वंशवृद्धिं यशः शान्तिं देहि मे वरदायिनी कुलदेवीं शरणं वन्दे कुलसंरक्षणे रतां पितृदेवता संयुक्तां दोषनाशकरीं सदा कुलस्य मूलं देवी त्वं पितरः पालनं सदा तयोः कृपाप्रसादेन शान्तिर्भवतु मे गृहे अज्ञातकृतदोषाश्च ज्ञाताश्चापि मया कृतान् कुलपितृकृपादृष्ट्या शमय त्वं नमोऽस्तु ते पितृऋणप्रभवाः क्लेशाः कुलदोषसमुद्भवाः तव स्मरणमात्रेण नश्यन्तु देवि सर्वदा यत्र यत्र कुलोत्पत्तिर्वर्तते मम सर्वदा तत्र तत्र सुखं शान्तिं स्थापय त्वं जगन्मयी अपुत्रता दरिद्रत्वं रोगशोकभयाकुलं कुलपितृप्रसादेन विनश्यतु नमोऽस्तु ते निवर्तय गृहकलहं बाधां च विविधां शुभे कुलदेवी नमस्तुभ्यं पितृशान्तिप्रदायिनी गूढदोषाः समुत्पन्नाः पूर्वजैः सञ्चिताः किल तव पूजा प्रभावेण शान्तिं यान्तु न संशयः कुलदेवी पितृसहिता रक्ष मां शरणागतं वंशवृद्धिं यशः शान्तिं देहि मे वरदायिनी कुलदेवीं शरणं वन्दे कुलसंरक्षणे रतां पितृदेवता संयुक्तां दोषनाशकरीं सदा कुलस्य मूलं देवी त्वं पितरः पालनं सदा तयोः कृपाप्रसादेन शान्तिर्भवतु मे गृहे अज्ञातकृतदोषाश्च ज्ञाताश्चापि मया कृतान् कुलपितृकृपादृष्ट्या शमय त्वं नमोऽस्तु ते पितृऋणप्रभवाः क्लेशाः कुलदोषसमुद्भवाः तव स्मरणमात्रेण नश्यन्तु देवि सर्वदा यत्र यत्र कुलोत्पत्तिर्वर्तते मम सर्वदा तत्र तत्र सुखं शान्तिं स्थापय त्वं जगन्मयी अपुत्रता दरिद्रत्वं रोगशोकभयाकुलं कुलपितृप्रसादेन विनश्यतु नमोऽस्तु ते निवर्तय गृहकलहं बाधां च विविधां शुभे कुलदेवी नमस्तुभ्यं पितृशान्तिप्रदायिनी गूढदोषाः समुत्पन्नाः पूर्वजैः सञ्चिताः किल तव पूजा प्रभावेण शान्तिं यान्तु न संशयः कुलदेवी पितृसहिता रक्ष मां शरणागतं
वंशवृद्धिं यशः शान्तिं देहि मे वरदायिनी कुलदेवीं शरणं वन्दे कुलसंरक्षणे रतां पितृदेवता संयोक्तां दोषनाशकरीं सदा कुलस्य मूलं देवी त्वं पितरः पालनं सदा तयोः कृपाप्रसादेन शान्तिर्भवतु मे गृहे अज्ञातकृतदोषांश्च ज्ञाताश्चापि मया कृतान् कुलपितृकृपादृष्ट्या शमय त्वं नमोऽस्तु ते पितृऋणप्रभवाः क्लेशाः कुलदोषसमुद्भवाः तव स्मरणमात्रेण नश्यन्तु देवि सर्वदा यत्र यत्र कुलोत्पत्तिर्वर्तते मम सर्वदा तत्र तत्र सुखं शान्तिं स्थापय त्वं जगन्मयी अपुत्रता दरिद्रत्वं रोगशोकभयाकुलं कुलपितृप्रसादेन विनश्यतु नमोऽस्तु ते निवर्तय गृहकलहं बाधां च विविधां शुभे कुलदेवी नमस्तुभ्यं पितृशान्तिप्रदायिनी गूढदोषाः समुत्पन्नाः पूर्वजैः सञ्चिताः किल तव पूजा प्रभावेण शान्तिं यान्तु न संशयः कुलदेवी पितृसहिता रक्ष मां शरणागतं वंशवृद्धिं यशः शान्तिं देहि मे वरदायिनी कुलदेवीं शरणं वन्दे कुलसंरक्षणे रतां पितृदेवता संयोक्तां दोषनाशकरीं सदा कुलस्य मूलं देवी त्वं पितरः पालनं सदा तयोः कृपाप्रसादेन शान्तिर्भवतु मे गृहे अज्ञातकृतदोषांश्च ज्ञाताश्चापि मया कृतान् कुलपितृकृपादृष्ट्या शमय त्वं नमोऽस्तु ते पितृऋणप्रभवाः क्लेशाः कुलदोषसमुद्भवाः तव स्मरणमात्रेण नश्यन्तु देवि सर्वदा यत्र यत्र कुलोत्पत्तिर्वर्तते मम सर्वदा तत्र तत्र सुखं शान्तिं स्थापय त्वं जगन्मयी अपुत्रता दरिद्रत्वं रोगशोकभयाकुलं कुलपितृप्रसादेन विनश्यतु नमोऽस्तु ते निवर्तय गृहकलहं बाधां च विविधां शुभे कुलदेवी नमस्तुभ्यं पितृशान्तिप्रदायिनी गूढदोषाः समुत्पन्नाः पूर्वजैः सञ्चिताः किल तव पूजा प्रभावेण शान्तिं यान्तु न संशयः कुलदेवी पितृसहिता रक्ष मां शरणागतं वंशवृद्धिं यशः शान्तिं देहि मे वरदायिनी कुलदेवीं शरणं वन्दे कुलसंरक्षणे रतां पितृदेवता संयोक्तां दोषनाशकरीं सदा कुलस्य मूलं देवी त्वं पितरः पालनं सदा तयोः कृपाप्रसादेन शान्तिर्भवतु मे गृहे अज्ञातकृतदोषांश्च ज्ञाताश्चापि मया कृतान् कुलपितृकृपादृष्ट्या शमय त्वं नमोऽस्तु ते पितृऋणप्रभवाः क्लेशाः कुलदोषसमुद्भवाः तव स्मरणमात्रेण नश्यन्तु देवि सर्वदा
यत्र यत्र कुलोत्पत्तिर्वर्तते मम सर्वदा तत्र तत्र सुखं शान्तिं स्थापय त्वं जगन्मयी अपुत्रता दरिद्रत्वं रोगशोकभयाकुलं कुलपितृप्रसादेन विनश्यतु नमोऽस्तु ते निवर्तय गृहकलहं बाधां च विविधां शुभे कुलदेवी नमस्तुभ्यं पितृशान्तिप्रदायिनी गूढदोषाः समुत्पन्नाः पूर्वजैः सञ्चिताः किल तव पूजा प्रभावेण शान्तिं यान्तु न संशयः कुलदेवी पितृसहिता रक्ष मां शरणागतं वंशवृद्धिं यशः शान्तिं देहि मे वरदायिनी कुलदेवीं शरणं वन्दे कुलसंरक्षणे रतां पितृदेवता संयुक्तां दोषनाशकरीं सदा कुलस्य मूलं देवी त्वं पितरः पालनं सदा तयोः कृपाप्रसादेन शान्तिर्भवतु मे गृहे अज्ञातकृतदोषांश्च ज्ञाताश्चापि मया कृतान् कुलपितृकृपादृष्ट्या शमय त्वं नमोऽस्तु ते पितृऋणप्रभवाः क्लेशाः कुलदोषसमुद्भवाः तव स्मरणमात्रेण नश्यन्तु देवि सर्वदा यत्र यत्र कुलोत्पत्तिर्वर्तते मम सर्वदा तत्र तत्र सुखं शान्तिं स्थापय त्वं जगन्मयी अपुत्रता दरिद्रत्वं रोगशोकभयाकुलं कुलपितृप्रसादेन विनश्यतु नमोऽस्तु ते निवर्तय गृहकलहं बाधां च विविधां शुभे कुलदेवी नमस्तुभ्यं पितृशान्तिप्रदायिनी गूढदोषाः समुत्पन्नाः पूर्वजैः सञ्चिताः किल तव पूजा प्रभावेण शान्तिं यान्तु न संशयः कुलदेवी पितृसहिता रक्ष मां शरणागतं वंशवृद्धिं यशः शान्तिं देहि मे वरदायिनी कुलदेवीं शरणं वन्दे कुलसंरक्षणे रतां पितृदेवता संयुक्तां दोषनाशकरीं सदा कुलस्य मूलं देवी त्वं पितरः पालनं सदा तयोः कृपाप्रसादेन शान्तिर्भवतु मे गृहे अज्ञातकृतदोषांश्च ज्ञाताश्चापि मया कृतान् कुलपितृकृपादृष्ट्या शमय त्वं नमोऽस्तु ते पितृऋणप्रभवाः क्लेशाः कुलदोषसमुद्भवाः तव स्मरणमात्रेण नश्यन्तु देवि सर्वदा यत्र यत्र कुलोत्पत्तिर्वर्तते मम सर्वदा तत्र तत्र सुखं शान्तिं स्थापय त्वं जगन्मयी अपुत्रता दरिद्रत्वं रोगशोकभयाकुलं कुलपितृप्रसादेन विनश्यतु नमोऽस्तु ते निवर्तय गृहकलहं बाधां च विविधां शुभे कुलदेवी नमस्तुभ्यं पितृशान्तिप्रदायिनी गूढदोषाः समुत्पन्नाः पूर्वजैः सञ्चिताः किल तव पूजा प्रभावेण शान्तिं यान्तु न संशयः कुलदेवी पितृसहिता रक्ष मां शरणागतं
वंशवृद्धिं यशः शान्तिं देहि मे वरदायिनी कुलदेवीं शरणं वन्दे कुलसंरक्षणे रतां पितृदेवता संयुक्तां दोषनाशकरीं सदा कुलस्य मूलं देवी त्वं पितरः पालनं सदा तयोः कृपाप्रसादेन शान्तिर्भवतु मे गृहे अज्ञातकृतदोषाश्च ज्ञाताश्चापि मया कृतान् कुलपितृकृपादृष्ट्या शमय त्वं नमोऽस्तु ते पितृऋणप्रभवाः क्लेशाः कुलदोषसमुद्भवाः तव स्मरणमात्रेण नश्यन्तु देवि सर्वदा यत्र यत्र कुलोत्पत्तिर्वर्तते मम सर्वदा तत्र तत्र सुखं शान्तिं स्थापय त्वं जगन्मयी अपुत्रता दरिद्रत्वं रोगशोकभयाकुलं कुलपितृप्रसादेन विनश्यतु नमोऽस्तु ते निवर्तय गृहकलहं बाधां च विविधां शुभे कुलदेवी नमस्तुभ्यं पितृशान्तिप्रदायिनी गूढदोषाः समुत्पन्नाः पूर्वजैः सञ्चिताः किल तव पूजा प्रभावेण शान्तिं यान्तु न संशयः कुलदेवी पितृसहिता रक्ष मां शरणागतं वंशवृद्धिं यशः शान्तिं देहि मे वरदायिनी श्रीकुलदेवी कुलपितृदोषशान्तिस्तोत्रं कुलदेव्यार्पणमस्तु।